एहि जग के सफल करा तै बढ़िया से सीख कर देलहुँ सबगोटा। हाँ, अपनो सब सीख भऽ गेल। हाँ, कहि देबै पहिने तऽ अथी प्रक्रिया ने ओकर जल छीट देलियै। आब अपना अपना आसन के आगू में पुनन्तु महादेव जनः पुनन्तु मनसा धिया पुनन्तु विश्वाभूतानि जातवेदः पुनहि माम आसन शोधने विनियोगः। और आसन जे छै शुद्ध भऽ गेलै। आसन के बाद जे छै ने सब अपना सबके आगू में ने अक्षत, हाँ बस अक्षत फूल राखल छै, ई लऽ कऽ सब देवता पितर के प्रणाम करे के और दुनू हाथ जोड़ कऽ एना कऽ अक्षत फूल सब मिला कऽ। हाँ हाँ, नहीं हम सब कहै छियै, हाँ खाली सुनैत रहियौ। हाथ जोड़ कऽ सब देवी देवता के ध्यान करबै। हरि ओम स्वस्ति न इन्द्रो बृहस्पतिः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पृथगस्यामरुता पृथ्वीमातरः शुभं यावानो विदते कुजगमय अग्निजिह्वामनवः सूरचक्षसो विश्वेनो देव अवसागमन्निहावद्रं कर्णेभिः शृणुयाम देव भद्रं पशेर्माक्षैर्यजत्राः स्थिरैरङ्गैः पुष्परागुंसस्तनो विदसेमहि वैतं यदायुः शतमिन्नु अन्तिरेवाजत्रागसगराजरसन्तदेनाम पुत्रासो प्रपितरो भवन्ति मानो मध्यारे ऋततायुर्गन्तेः अदितिर्भैरदितिरन्तरिक्षमदितिं माता सपिता सपुत्रः विश्वे देव अदितिः पञ्चजनम् अदितिर्जातमदितिर्जनित्वम् यौहौ शान्तिरन्तरिक्षगुं पृथिवी शान्तिरापः शान्तिरोभव शान्तिरेव नृपतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्ति शान्तिरेव शान्ति सामा शान्तिरेव यतः संयते ततो नो अभयं गुरु सन्नः कुरु भयं नः पशुपः गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे त्वा भूपतिं हवामहे अन्ये अम्बिके अम्बालिके नमानयति सत्तम ससत्य सुभद्रिता कान्तेन वासं। ओम श्रीमन्महागणाधिपतये नमः। अपना अपना बायां हाथ में अक्षत फूल को रख लो, बायां हाथ में, और कनका कनका जब नमः को है एकरा एहिमे से कनका उठा कऽ जब हम नमः करे ना तो पत्ता को रख दू नमः कनका कनका हम जब नमः करे तो ओम श्रीमन्महागणाधिपतये नमः। हम से कनका उठा कऽ तू काय का कह सके तो ओम श्रीमन्महागणाधिपतये नमः। ओम लक्ष्मीनारायणाभ्यां नमः। ओम महेश्वराभ्यां नमः। ओम सतीपुरंदराभ्यां नमः। ओम मातृपितृ चरणकमलेभ्यो नमः। ओम गुरु चरणकमलेभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। ओम वास्तुपुरुषेभ्यो नमः। ओम एतत्क्रमप्रधानदेवताभ्यो नमः। ओम सर्वेभ्यो देवदेवताभ्यो नमः। ओम सिद्धिर्सिद्धिदेवताय श्रीमन्महागणाधिपतये नमः। और कनका कनका जल जा रहा दुनिया मना मना कर है कनका जल ओम पाद्यम आरोघम आचमनम सर्वेभ्यो देवदेवताभ्यो नमः। और दूधी के रहर मुड़ी रखल इकट्ठा दियो ने सब गोटा। हाँ कनका ओम कान्दाद कान्दाद परो हिंदे परिभः पुरुषस्परे एवं ध्रुवेण प्रथमं सहस्रेण सतेन च ध्रुवाङ्कुरां समर्पयामि कुलवृद्धेः विष्णुदेवाय कृते नमो नमः। अब जल से जोड़ दिया। ओम सर्वेभ्यो देवेभ्यो स्वागतार्थे पाद्यर्घ्याचमनं समर्पयामि नमो नमः। जल से जोड़ का बहुत हो गया। हाँ हाँ, काल्हि खन देबैत रहब, काल्हि फूलक हार जोड़। आप। देवता के बजलियै हँ, हुनका सबके स्वागत कऽ लियौ, प्रणाम कऽ के कहियौ। ओम सुमुखस्य ग्रन्थकश्च कपिलो गौकर्णका लम्बोदरस्य विष्णो विघ्ननाशो विनायकम् ब्रह्मचेतरगणाभक्तो भालचन्द्रो गजाननम् द्वादशेतानि नामानि यापथेतसुयापतिः विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटश्चैव विघ्नं तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्ते। अनुसिद्धार्थसिद्धार्थं तीर्थो यासुरासुरे सर्वे विघ्नाः तस्मै गणाधिपतये नमो नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। विष्णुपते विनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणी नमोऽस्तुते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सदा नमोऽस्तुते। ॐ चामुण्डे देवता त्रिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेस्त्वां लाभस्तेषां पुरस्तेषां पराभवा एतस्तं हृदयस्यामो मङ्गलाय तमो हरिः। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरु।